हुंडा ही समस्या भारतीय समाजात आजकाल गंभीर रूप धारण करायला लागलेली आहे. भारतीय विवाह संस्थेला हुंडा हा एक शापच आहे. आपल्या मुलीच्या सुखासाठी आपलं सर्वस्व गमावणारे आईवडील आणि त्या सर्वस्वाचा निगरगट्टपणे स्वीकार करणारे वरपिते आपल्याला ठाई ठाई भेटतात. आपण आज जी श्रुतिका ऐकणार आहोत तिचा विषय सुद्धा हुंडा हाच आहे. सत्यरंजन हा एक तरुण ध्येयवादी डॉक्टर सुषमा नावाच्या एका चलाख, बुद्धिमान परंतु गरीब शिक्षकाच्या मुलीवर त्याचा जीव जडतो. एकुलत्या एक मुलाचा प्रेमहट्ट पुरवण्यासाठी त्याचे वडील डॉक्टर गोडबोले लग्नाला परवानगी देतात. पण सुषमाच्या वडिलांकडून 1,00,000 रुपये हुंड्याची रक्कम गुपचूप उकळतात. हुंड्याची रक्कम उभी करताना सर्वस्व गमावलेले सुषमाचे वडील शेवटी आत्महत्या करतात. हुंड्याच्या रकमेतून अशा प्रकारे सत्यरंजनसाठी प्रासाद, छे छे, सुषमाच्या वडिलांची समाधी बांधली जाते. विद्यार्थी जनाः सभ्याश्च अद्य अस्मिन् आयुर्विज्ञान महाविद्यालये परिसंवादः आयोजितः. अस्य परिसंवादस्य विषयः वैद्याः तारकाः मारकाः वा इति. परिसंवादं श्रोतुं भवन्तः सर्वेपि एतावत्या महत्या संख्यया समुपस्थिताः. अहं सर्वेभ्यः स्वागतं व्याहरामि. अस्मिन् विषये प्रथमं सत्यरंजन गोडबोले नाम छात्रः स्वीयान् विचारान् प्रकटीकरिष्यति. सत्यरंजन गोडबोले. सखायः, सख्यः, भाविनो रुग्णाश्च. समाजे जनानां मनसि वैद्यानां विषये काचित् भीतिः वर्तते तत् सत्यं. तथापि समाजस्य कृते वैद्याः आवश्यकाः एव. तान् विना को नाम जनानां पीडानिवारणं करिष्यति? कस्तान् व्याधिविमुक्तान् करिष्यति? व्याधिपीडितो रुग्णः यदा वैद्यं पश्यति तदा सः तं साक्षात् देवदूतं मन्यते. वैद्यः तस्य उपचारं करोति, तं रोगात् मोचयति. परं यदा शुल्कस्य विषयः आगच्छति तदा रुग्णः वैद्यमेव शत्रुभूतं राक्षसभूतं वा मन्यते. आत्मानं वञ्चितमिव गणयति. स्वास्थ्ये प्राप्ते रुग्णः वैद्यं न पश्यति. वैद्य एव पञ्चत्वं गच्छतु इति काङ्क्षति. आयुर्विज्ञानस्य अध्ययनार्थं महान् धनराशिः अपेक्षते. अस्मिन् विषये उपाधिं प्राप्तुं बहूनां वर्षाणां लक्षपरिमितानां रूप्यकाणां च व्ययः कर्तव्यो भवति. तस्य सर्वस्य प्रतिप्राप्तिः अस्माभिः किं न कर्तव्या? रुग्णस्य स्वास्थ्यं सम्पादयन् तस्मै जीवनं प्रयच्छन् भिषग्वरः रुग्णैः विस्म्रियते इति एतत्तु केवलं कृतघ्नत्वं, सत्यं कृतघ्नत्वम्. अतोऽहं ब्रवीमि, वैद्याः तारकाः एव, कृतघ्नाः रुग्णाः एव तेषां मारकाः. श्रोतारः तूष्णीं भवत. वैद्यानां पक्षम् आश्रित्य अतीव दृढं समर्थनं कृतं सत्यरंजनेन. अस्य विषयस्य प्रतिवादं करिष्यति कुमारी सुषमा खरे नाम वाङ्मयशाखायाः विद्यार्थिनी. कुमारी सुषमा खरे. अनुगृहीतास्मि. भाविनो भिषग्वरेण्याः उपस्थिताः सभ्याश्च. अधुना भवद्भिः यत् भाषणं श्रुतं तत् नितराम् अर्थशून्यं. किं तेषां वक्तृमहाशयानां नाम? सत्यरंजन गोडबोले इति. तेषां नाम्नि सत्यशब्दः, परं भाषणे सत्यस्यैव अभावः. गोडबोले नाम मधुरभाषिणस्ते, परं असत्यं मधुरं भाषितं तैः. तथापि अस्य विषयस्य प्रतिवादं करोम्यहम्. भिषजः किं कुर्वन्ति? विना कारणं
शुष्काः परीक्षाः तैः अनुष्ठीयन्ते रुग्णानां। वैद्यानां काचित् शृङ्खला इव वर्तते। तेन एकस्मात् वैद्यात् अपरं वैद्यं प्रति रुग्णानां भ्रमणं तैः कार्यते। अहो, स्वल्पस्य व्याधिलेशस्य कृतेपि ते रुग्णस्य रक्तभारं, हृदयालेखं, क्षकिरणचित्रं च पश्यन्ति। किं तत् प्रतिवारम् आवश्यकम्? तेन रुग्णस्य महान् धनव्ययः भवति, वैद्यानां च महती धनप्राप्तिः। किमेतत् देवदूतानां लक्षणम्? अन्यस्य पीडायाः उपयोगं कृत्वा स्वकीयसुखस्य प्राप्तिः इति। अयं तु दुर्जनानां मार्गः। नूतना अपि वैद्याः एकस्मिन् एव वर्षे प्रासादान् रचयितुं प्रभवन्ति। मोटारयानं, दूरध्वनिः इति विविधानि यन्त्राणि क्रीत्वा स्वीयसुखे वृद्धिं कुर्वन्ति। सर्वासाम् अपि स्त्रीणां प्रसूतिसमये ते शल्यकर्म कुर्वन्ति। का तत्र आवश्यकता? परं सा भवति। किमर्थम्? यतः वैद्यस्य पत्नी पाकगृहे शीतपेटिकां, मिश्रणयन्त्राणि च आनेतुमिच्छति। नूतनानि परदेशात् आगतानि वस्त्राणि क्रेतुमिच्छति। वैद्यानां च अपत्यानि परदेशेषु एव अध्ययनं कुर्वन्ति। किमर्थम्? तत्रस्थं ज्ञानं प्राप्य पुनरपि अत्रस्थानां दीनानां, दुर्बलानां च रक्तशोषणम् एव कर्तुं। भवतु, किमनेन कृष्णाङ्गारस्य घर्षणेन? स तु कृष्ण एव स्यात्। वैद्यानां तु कृष्णधनं वर्धते एव। अतएव अस्मादृशां सामान्यजनानाम् इयं मतिः यत् वैद्यानां मध्ये केचन समाजस्य तारकाः स्युर्नाम, परं प्रायः बहवो वैद्याः समाजस्य वञ्चकाः, मारकाः एव। साधु साधु, अभिनन्दनम्। अनुगृहीतास्मि। सज्जनाः, समाप्तम् अद्यतनं परिसंवादकार्यं। सर्वेभ्यः श्रोतृभ्यः धन्यवादाः। ननु श्रूयताम्, अहं सत्यरञ्जन गोडबोले नामास्मि। किं घटिकामात्रेण अहं भवन्तं विस्मृतवती इति भवान् मन्यते? न, तथापि दत्तः परिचयः। कथमहं भवत्सदृशां भिषजां विस्मरणं करिष्यामि? भवतु, कुत्र प्रस्थितो भवान्? परिसंवादानन्तरं चहापानार्थमपि भवती नैवागता। प्राचार्यैः कथितं बसयानार्थं स्थानकं गता स्यात् भवती। ते च माम् उक्तवन्तः, सत्यरञ्जन गच्छ, स्कूटरयानेन सुषमां गृहं प्रापय इति। अतोऽहं त्वरया इह आगतः। तर्हि गुरूणाम् आज्ञा इति भवान् अत्र प्राप्तः? न तथैवेति न, सुषमे अपि सम्बोधयामि अत्र भवतीं सुषमेति नाम्ना। मास्तु विकल्पः। समाप्तः परिसंवादः। सुषमे, अलम् अधुना आयुर्विज्ञानमहाविद्यालयस्य विद्यार्थिनां प्रतिपक्षीभूय आगम्यतां मया सह। अहं त्वां गृहं प्रापयामि। एवं भवतु, गुरूणाम् एव आज्ञा। कथं तां न परिपालयामि? अवश्यम् एव आगन्तव्यं मया भवता सह। एहि गच्छावः। तात, ननु अद्य अतिथिः प्राप्तः अस्मद्गृहम्। अयं डॉक्टर सत्यरञ्जन गोडबोले महाशयः, अपि च वैद्यराज। अयं मे तातः। अभिवादये। आयुष्मान् भव। इदमासनम् उपविश। अनुगृहीतोऽस्मि। सत्यरञ्जन, मातुः वियोगानन्तरं बाल्यात् प्रभृति तातेनैव मम पोषणं कृतम्।
अस्मिन् एव वर्षे सेवानिवृत्तः अध्यापकः आसीत् तातः अत्रैव पाठशालायां। सुषमे पृच्छ डॉक्टर महाभागान् ते चहापेयं स्वीकरिष्यन्ति कॉफी पेयं वा इति। अलम् उपचारैः चहापेयं स्वीक्रियते मया। शर्करायास्तु प्रमाणं किञ्चित् अधिकम् अपेक्षते, यतः अस्माकं नाम एव गोडबोले इति। मधुरभाषिणः मधुरभक्षिणः च वयम्। किन्तु सत्यरञ्जन गोडबोले नामां छात्रः यः 10 वर्षेभ्यः प्राक् अस्मत् पाठशालातः शालान्तपरीक्षायां प्रथमक्रमाङ्केन उत्तीर्णः। एवं किं भवन्तः ते एव भाईखरे इति नाम्ना प्रसिद्धः अध्यापकः? एवं तर्हि महत् परिवर्तनं सञ्जातम् अत्र भवतां शरीरे। अथ किं वृद्धोऽस्मि सञ्जातः, अपि च वस्त्रेषु अपि परिवर्तनं मया कृतम्। अधुना अहं सेवानिवृत्तः, अल्पमूल्यानि एव वस्त्राणि मम योग्यानि। क्षन्तव्योऽहम्, विस्मृतवान् अहं भवन्तं, न अभिज्ञातं मया। भवतु। गृह्यतां चहापेयम्। अस्तु, आपृच्छे तावदिदानीं। गम्यतां पुनर्दर्शनाय। पुनरपि आगन्तव्यं सत्यरञ्जन। अवश्यम्। अये भवान्, आगम्यताम्। सुषमे, अद्य प्रातः वृत्तपत्रे पठितं BA परीक्षायां प्रथमक्रमाङ्को लब्धः त्वया इति। तस्मात् अभिनन्दनं कर्तुं समागतोऽहम्। अयं कुसुमस्तबकः, गृहाण इमम्। अनुगृहीतास्मि। ननु भवतोऽपि अभिनन्दनं कर्तव्यं मया। किमर्थम्? MD परीक्षायां भवता प्रथमक्रमाङ्को लब्धः इति मया पठितं गते एव सप्ताहे। परं त्वं तु नैव आगतासि मद्गृहं प्रति अभिनन्दनं कर्तुं। मया चिन्तितं किं? भवन्तः महाजनः, श्रीमन्तः, प्रतिष्ठावन्तः, अहं तु दरिद्रस्य। मामेवं। वस्तुतः तस्मिन् दिने परिसंवादसमये तव विचाराणां प्रगल्भतां दृष्ट्वैव तव असामान्यत्वं मया ज्ञातम्। अहं तु एवं चिन्तितवान् यद् अयं परिचयः सततं वृद्धिमेव गच्छतु इति। तर्हि कच्चित् कुपिता न भविष्यसि? नैव। स्पृहयामि खलु गुणेभ्यस्तव। किमिति तूष्णीभूतासि? अपि नैतद् रुचिकरं ते? न तथा, परं वस्तुस्थितिज्ञा अहम्। अपि च भूमिं स्थित्वा आकाशस्थं चन्द्रं ग्रहीतुं बालादन्यः को नाम प्रवर्तेत? अलमेवं भाषित्वा। जानामि त्वां गुणैः श्रेष्ठां। धन्यः खलु सः यस्ते सहचरो भवेत्। सुषमे, अपि पृच्छामि त्वां किमपि? विश्रब्धतया। अहमेवं प्रष्टुमिच्छामि यत् मद्विषये किं त्वं मन्यसे? अहं किं मे मतेन? अस्ति मम कोऽपि स्वप्नः। तस्य स्वप्नस्य सत्यतां परीक्षे। किं स्थानं मे भवतां स्वप्ने? अवश्यं वर्तते स्थानम्। अहं चिन्तयामि नचिरादेव एकं रुग्णालयं स्थापयिष्यामि। तत्र दीनानां दरिद्राणां चिकित्सा भवेत्, शल्यकर्म भवेत्, स्वास्थ्यं भवेत्, स्वल्पमूल्येन अथवा विनामूल्यमेव। अपीदं सत्यं भवेत्? सत्यमेव भवेत्। यदि लभेय काञ्चन उदात्ततमां सहचरीं। किं त्वं मन्यसे? या काचन भवत्सदृशी आयुर्विज्ञान निपुणा स्यात् सा एव अस्मिन् कार्ये सहायभूता भवितुमर्हति। नहि, आयुर्विज्ञान निपुणां सहचरीं नाहमिच्छामि। तर्हि? किन्तु मनसा वचसा कर्मणा च उदात्ततमां आनन्ददीपस्य ज्योतिरिव शान्तां सहचरीम् अन्विष्यामि। तस्याः ज्योतिष्कलिकायाः प्रकाशे
मम मार्गः सुगमो भविष्यति। का नाम अधन्या भवन्तं न स्वीकरिष्यति? तर्हि त्वं परं- त्वं परम् अहं केवलं दरिद्रस्य शालाध्यापकस्य कन्या। तव पिता श्रीमान् भिषग्वरः, त्वमपि भिषग्वरः, महदन्तरम् आवयोः। मम पित्रा कथञ्चित् वर्धिता अहम् एकाकिनी इति कृत्वा भवतः पितृचरणैः भवतः कृते महान् धनव्ययः कृतः। तेषाम् अपेक्षाः अपि उच्चैस्तमाः स्युः। कस्यचन धनिकस्यैव कन्यां ते स्नुषारूपेण इच्छेयुः। अपि कश्चित् श्रीमान् वरपिता दरिद्रां स्नुषां स्वीकरिष्यति? तत्तु तिष्ठतु। सुषमे, किं नाहम् अभिमतस्तव? न तथा, परं यद्यपि दरिद्रा तथापि नाहम् अभिमानशून्या। यदि एतादृशीम् एव मां भवान् स्वीकरिष्यति तर्हि नास्ति मे विरोधः। किं सत्यं? भवतु भवतु, गृहाण इमं दुग्धमोदकम्। अहमपि तुभ्यं दुग्धमोदकं यच्छामि। किमर्थम्? तव परीक्षायाम् अहम् उत्तीर्णः इति हेतोः। अये सुषमायाः मातृश्वसः, आगम्यताम् आगम्यताम्। भाई, सत्वरम् आगच्छ इति सन्देशः प्रेषिता भवता, अतोऽहम् आगता। वस्तुतः अस्थिविकारेण पीडिता अहं न कुत्रापि गन्तुम् उत्साहे न च शक्नोमि। भवतु, कीदृशं कार्यम्? मातृश्वसः विश्रम्यतां मुहूर्तं सर्वं कथयिष्यामि। सुषमे, मातृश्वसुः कृते चहापेयं सिद्धं कुरु। अपि च मत्कृतेऽपि भवतु स्वल्पं चहापेयम्। एवं? मातृश्वसः, किं वा डॉक्टर गोडबोले महोदयाः तव परिचिताः? ते डॉक्टर गोडबोले महोदयाः चटकोद्यानस्थाः वा? ते एव। सम्यक् परिचितास्ते मम। अतीव धनलोभिनः। किं तेषां सञ्जातम्? न किमपि सञ्जातं, परम् अधुना भविष्यति। तेषां सुतः सत्यरञ्जनः नाम अस्ति। सः सुषमायाम् अनुरक्तः, स च तया सह विवाहं कर्तुम् उद्युक्तः। अतः त्वां पृच्छामि। किं निश्चितो विवाहः? निश्चितप्रायः। कथम् एतद् भवेत्? भवान् सेवानिवृत्तः अध्यापकः, ते तु श्रीमन्तः व्यवसायवन्तः। किं भवान् दास्यति तेभ्यः वरदक्षिणारूपेण? विना वरदक्षिणां ते विवाहस्य कृते नैव अनुमतिं प्रदास्यन्ति। अपि च महाधूर्तास्ते। जानामि जानामि, परं सत्यरञ्जनो जानाति वस्तुस्थितिं। न वरदक्षिणामपेक्षते सः, तथोक्तं तेन सुषमायाः समीपे। एवं मातृश्वसः, सत्यरञ्जनस्तु न पितृसदृशः। अपि च मासद्वयानन्तरं स नागपुरं गमिष्यति। तत्र तेन शासकीय रुग्णालये सेवा लब्धा। तत्र च कञ्चित् कालं स्थास्यावः आवाम्। तदनन्तरं सः अत्रैव पुण्यपत्तने चटकोद्याने रुग्णालयं स्थापयितुम् इच्छति। नेच्छति सः वरदक्षिणां। दीनानां रुग्णानां सेवां कर्तुम् इच्छति सः। उदारहृदयः खलु सः। कामं स उदारहृदयः स्यात्, वरदक्षिणां च नेच्छेत्। परं तस्य पिता तत् कथम् अनुमन्येत? स तु 10,00,000 वरदक्षिणां काङ्क्षति इति श्रूयते। परं मया सत्यरञ्जनाय निवेदितं सर्वं। स च अनुकूलः। तत् सत्यं, परं तस्य पिता किं करिष्यति न जाने। मातृश्वसः, किं तर्हि मया कर्तव्यम्? अहं मन्ये भवता सत्यरञ्जनस्य पितुः समक्षं सर्वं स्पष्टतया कथनीयम्। तदनन्तरमेव यत्किमपि निर्धारणीयम्। स वृद्धः यत् यत् वदेत् तत् सर्वं श्रोतव्यम्। भवतु, दैवमेव अधुना शरणम्।
अस्मिन् प्रभातसमये उद्योगशून्यः कोऽयं सम्प्राप्तः? नमो नमः डॉक्टर गोडबोले महाभागाः, नमो नमः। क्षम्यताम्, नाहं गृहे रुग्णपरीक्षां करोमि। रुग्णालये एव द्रष्टव्योऽहं भवता। क्षम्यतां, नाहं रुग्णः, अहं भाई खरे नाम सेवानिवृत्तः अध्यापकः। सुषमा मे कन्या। सत्यरञ्जनः भवन्तं सर्वं कथितवान् इति माम् उक्तवान्, तदर्थम् आगतोऽहम्। भवतु भवतु, उपविश्यताम्। नास्ति मम सविधे समयः। सत्यरञ्जनेन भवतां दुहितृविषये मम पुरस्तात् उक्तमेव, परं भवन्तोऽपि किञ्चित् शृण्वन्तु। सत्यरञ्जनस्य कृते बहवः वधूपितरः प्रतिदिनं मां द्रष्टुम् आगच्छन्ति। प्रायस्ते सर्वेऽपि धनिकाः। तं गृहजामातरम् अपि कर्तुं केचिदिच्छन्ति। ह्यः एव मुम्बापुरीतः कश्चन उद्योगपतिः आगतः। 10 लक्षरूप्यकात्मिकां वरदक्षिणां दातुं स सिद्धः। परं मम कन्यापि 10 लक्षेषु श्रेष्ठतमा अस्ति। स्यात्, परं वरदक्षिणार्थं 10 लक्षपरिमितं धनं वर्तते वा भवतां गृहे? 10 लक्षपरिमितं धनं? कथमेतद्धनं मम सविधे स्यात्? खरे महोदयाः, श्रूयताम्। सत्यरञ्जनो मम एक एव पुत्रः। तस्य अध्ययनार्थं बहुधनं मया व्ययीकृतम्। अधुना स रुग्णालयं स्थापयतु इति मे मतिः। तथा च एकः महान् प्रासादः तस्य कृते रचयितव्यः इति मम सङ्कल्पः। तदर्थं महतः धनराशेः आवश्यकता। महती वरदक्षिणा यदि लभ्यते तदा एव अयं मनोरथः पूर्णतां गच्छेत्। वस्तुतः एतावतीं वरदक्षिणां दातुम् अन्ये बहवः सिद्धाः, परं सत्यरञ्जनः भवतां कन्यायाम् अनुरक्तः। अतोऽहम् 1 लक्षपरिमितामेव वरदक्षिणां भवद्भ्यः स्वीकर्तुं सिद्धः। हाँ, सुवर्णालङ्कारास्तु स्वतन्त्रतया दातव्याः। किम् 1 लक्षपरिमिताः रूप्यकाः? किं खरे महाशय, निश्चितो वा कन्यायाः विवाहः? न अद्यापि, तथापि प्रयत्नं करोमि। किं लक्षपरिमिताः रूप्यकाः वर्तन्ते तव सविधे? कुतः आनयिष्यसि एतद्धनं? परं भवेदेव विवाहः। मम देहत्यागोऽपि भवेत्, परं सुषमायास्तु विवाहः भवेदेव। किं खरे महाशया, किं चिन्तयन्ति भवन्तः? अपि ज्ञातो मे अभिप्रायः भवता? अपि सम्मतं मम वचनं भवतां? लक्षपरिमितात् धनात् न्यूनं धनं तु नैव स्वीकरिष्यामि। भवतु भवतु, अङ्गीकरोमि भवतां वचनं। दास्ये कथञ्चित् भवताम् अभिप्रेतां वरदक्षिणां। परम् एका मम अभ्यर्थना। न किमपि सत्यरञ्जनाय वा सुषमायै वा कथनीयम्। अहम् अत्यन्तगुप्तरूपेण विवाहस्य दिवसे एव सर्वं धनं भवतां हस्ते स्थापयिष्यामि। साधु साधु। मम तावद् यद् भवेत् तद् भवतु। साधयामि। नमो नमः। नमो नमः। विवाहानन्तरं मासद्वयं सञ्जातम्। विवाहदिने एव सत्यरञ्जनस्य शासकीयरुग्णालये अत्र नागपुरे नियुक्तिः सञ्जाता। तेन अहमपि झटिति तेन सह अत्र आगता। तातस्य तु पत्रमपि नास्ति। किं सञ्जातं स्यात् तातस्य? श्वशुरमहोदयाः अद्यैव आगमिष्यन्ति इति पत्रं लब्धम्। भवतु, तानेव प्रक्षामि। पत्रम् इदं तु मातृश्वसुः पत्रं दृश्यते। किं लिखति सा? प्रियायै सुषमायै नैकाशिषः।
विवाहानन्तरं त्वं सत्वरं नागपुरं गता मासद्वयं सञ्जातम् अत्र का अवस्था सा त्वया न ज्ञायते। त्वं तु मन्यसे वरदक्षिणां विना मम विवाहः सञ्जातः इति। परं तव तातेन 1,00,000 वरदक्षिणा सत्यरञ्जनस्य पितुः हस्ते गुप्तरूपेण प्रदत्ता। तदर्थं तव पिता परम्परागतं स्वगृहं विक्रीतवान्। तथा च स्वकीयः भविष्यन्निर्वाहनिधिरपि तेन व्ययीकृतः। सुवर्णालङ्काराश्च प्रदत्ताः। अपि च गृहे वर्तमानानि सर्वाणि वस्तूनि विक्रीय स निधिरपि तेन तव श्वशुरेभ्यः दत्तः। तस्य धनस्य उपयोगः तव श्वशुरैः सिन्धुनगरमध्ये महतः प्रासादस्य रुग्णालयस्य च निर्मित्यर्थं क्रियते। गतसप्ताहात् प्रभृति तव पिता न कुत्रापि दृष्टः। सर्वैः चिन्तितं स त्वां द्रष्टुं गतः इति। परं यः सर्वैः ज्ञातं यत् तेन आत्महत्या कृता तस्य देहः सिन्धुनगरमध्ये हृदे लब्धः। त्वं झटिति ह्यः आगच्छ, सत्यरञ्जनमपि कथय, सोऽपि आगच्छतु, त्वदीया मातृश्वसा। किं तातेन आत्महत्या कृता? आत्मानं विक्रीय तेन इयति वरदक्षिणा प्रदत्ता, न च कथितं कस्मैचिदपि मम सुखार्थं तातः मृत्युं स्वीकृतवान्। हा तात, किं त्वया कृतम्? सुषमे, किं सञ्जातं? किमर्थं रोदिषि? पठ्यताम् इदं पत्रम्। किं मम तातेन वरदक्षिणा गृहीता? प्रासादस्य निर्मितिश्च प्रारब्धा। तव पितृचरणैः आत्महत्या कृता। कथमिदं सञ्जातं सुषमे? सर्वं गूढतया कृतं तातेन। तातः आगतः इति भाति। ते एव आगताः स्युः। अधुना भवता गृहस्य अन्तर्भागे एव स्थातव्यम्। अहमेव तैः सह सम्भाषणं करिष्यामि। सत्यरञ्जन, सुषमे, के भवन्तः? कं द्रष्टुमिच्छन्ति? सुषमे, कथमेवं वदसि? कुत्र वर्तते सत्यरञ्जनः? अहम् आगमिष्यामि इति तेन न ज्ञातं वा? ते रुग्णालयं गताः। श्वः भवद्भिः आगन्तव्यम्। श्वः एव भविष्यति तेषां दर्शनम्। सुषमे, अहं तव श्वशुरः, सत्यरञ्जनश्च मम पुत्रः। कथम् अयं परभावः? भवतां पुत्रः? कः पुत्रः? सत्यरञ्जनः। स तु अधुना मम पतिः। भवद्भिः 1,00,000 रूप्यकात्मकं धनं स्वीकृत्य मम पित्रे विक्रीतः सः। कथमद्यापि स भवतां पुत्रः? यदि तं द्रष्टुमिच्छन्ति भवन्तः तर्हि ममानुमतिं गृहीत्वैव तत् कर्तुमर्हन्ति भवन्तः। सुषमे, हाँ तूष्णीं। डॉक्टर गोडबोले महाशयाः, सुषमे इति एकवचनेन मां प्रति संबोधनं न शोभते भवताम्। अहं सौभाग्यवती सुषमा गोडबोले महोदया अस्मि। आदरपूर्वकम् एव मया सह भाषणं वरं भवताम्। अपि च अधुना भवतां प्रतिनिवर्तनम् एव वरम्। किं पुत्रदर्शनम् अकृत्वैव? तं विना स मम पुण्यपत्तने प्रासादः, सरुग्णालयः, ते अलङ्काराः किमैतैः सर्वैरपि। तस्य सुखस्यैव कृते मम वरदक्षिणायाः निर्बन्धः आसीत्। तस्य च प्रासादः अधुना सिद्धः। प्रासादः? अतः अत्रत्यां सेवां परित्यज्य पुण्यपत्तनम् एव आगच्छतु सः। तस्मिन् प्रासादे सः निवसतु। त्वमपि तत्रैव निवस। डॉक्टर गोडबोले महाशयाः, दरिद्राणां श्मशानचिकित्सा न तु प्रासादः। अमङ्गलाः एतादृशा प्रासादाः। ज्ञायते वा भवद्भिः यत् भवद्भ्यः वरदक्षिणां दातुं मम तातेन आत्महत्या कृता। तेन सर्वस्वं समर्प्य वरदक्षिणायाः पूर्णता कृता। भवद्भिश्च प्रासादः पूर्णतां नीतः। नैष प्रासादः किन्तु श्मशानचिकित्सा। भवताम् एव तत्र स्थानम्। नाहमिच्छामि तं प्रासादं द्रष्टुम्। हन्त मम
सर्वे स्वप्नाः भग्नाः भवतां प्रासादो नाम सर्वेषाम् अस्माकं श्मशानचितिः गच्छन्तु भवन्तः भवद्भिः ममापि श्मशानचितिः कर्तव्या सुषमे सुषमे मा गच्छ सुषमे सुषमे सुषमे